वेङ्कटेश प्रातः स्मरणं श्लोकत्रयं। प्रातः स्मरामि रमया सह वेङ्कटेशं मन्दस्मितं मुखसरोरुह कान्तिरम्यं माणिक्यकान्तिविलसन्मुकुटोर्ध्वपुण्ड्रं पद्माक्षलक्ष्ममणिकुण्डलमण्डिताङ्गं प्रातर्भजामि कररम्य सुशङ्खचक्रं भक्ताभयप्रदकटिस्थलदत्तपाणिं कौस्तुभलसन्मणिभूषणोद्यत् पीताम्बरं मदनकोटिसुमोहनाङ्गं प्रातर्नमामि परमाद्यपदारविन्दम् आनन्दसान्द्रनिलयं मणिनूपुराढ्यम् एतत्समस्तजगतामिति दर्शयन्तं वैकुण्ठमत्र भजतां करपल्लवेन। श्लोकत्रयस्य पठनं दिनपूर्वकाले दुरस्व प्रदूषशकुन दुर्भयपापशान्त्यै नित्यं करोति मतिमान् परमात्मरूपं। श्रीवेङ्कटेशनिलयं व्रजामि स्म योऽसौ श्रीगणगुरवे नमः इति वेङ्कटेशप्रातः स्मरणं श्लोकत्रयम्।